ऐं क्रीं श्रीं क्लीं बटुकाय नमः। बटुकमन्त्रस्याः देवी गायत्री छन्दा ब्रह्मा ऋषिः बटुदेवतां नागसुवत्राय तस्य यजमानस्याः हरिषापुरमधिरामनामधेया तस्याः कनिष्ठपौत्राय एतत्तागृहेण पितृश्राद्धब्रा बापा मार बापा पितृशस्त्रदैव पूर्वकं दिवसां सम्पर्कविहित श्राद्ध कर्तव्यं पिण्डदानाय हस्ते पटुधारण विनियोगाः अतसि कुसुमश्याम पद्माख्या पीतवाससं कदम्बमालेन कृष्ण ध्यायेदां नास्ति दुर्गतिं। ॐ कस्य कस्यां पश्यन्त्रयं यदि वारां त्रयसं तन्मे मस्तो त्रयसं मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनाः मङ्गलं पुण्डरीकाख्य मङ्गलं गृढधलापतेषां जयतेषां हृता तेषां पराजयाः पितृमातृचरणकमलेभ्यो नमः। मम पितृमातृचरणकमलेभ्यो नमः। गुरुब्रह्मा गुरुविष्णु गुरुदेव महेश्वरं गुरुसाक्षात् परं ब्रह्मं तस्मै श्रीगुरुवे नमः। ताम्रपात्रं दवातिलाहमोदकं गुभाख्यतगन्धपुष्पाख्यतं गृहीत्वा नमः विष्णोः गङ्गे च जमुनाश्चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलस्थले शनिरवां गुरुक्षेत्रे गया गङ्गा रेवा पुष्पराणि च एतानि पौर्णतीर्थानि एतत् गृहे पितृश्राद्धार्मे पिण्डदानाय सङ्कल्पमहं गुरुभ्यः नमः। श्री विष्णोः शुक्लाम्बरं धर विष्णु शशिवर्णं तत्र प्रसन्नवदनं ध्याये सुमार्ते सकलकल्याणं भाजनं तत्र जायते पुरुषोत्तमं तमनित्यं भजामि शरणहरि शङ्खचक्रं गदापाणिं द्वारिकां निलयास्तुता गोविन्दं पुण्डरीकाख्याः रक्षवां शरणगताः नमः। श्री विष्णोः अद्ययाः पौर्णयानि विशिष्टायं भूप्रादेशे मार्गश्रमासे कृष्णपक्षे अद्ययाः पञ्चम्यायां ऋतोः आदित्यवासरे हस्तानां श्रीभास्करे विचरासु चन्द्रमसि एवं ग्रहास्तारां वस्तुतेषु भौमादिग्रहा योगा लग्नां करणं मुहूर्तकालेषु सुखेशं विधिविधविशेषायां पर्णयं शोभनेथोः नागसोत्ताय तस्य चिरवानस्य पीतामह पञ्चनामधेयस्य पीतामह प्रपितामह जयनामधेयस्य पितामहीनां एषवा पिण्डस्थाने तनुन्ते सिद्धान्नमः नागसुवत्राय तस्या पितामह पञ्चनामधेयस्य पितामेषवा पिण्डपत्रस्थाने तनुन्ते सिद्धान्नमः प्रपितामहीनां जयनामधेयस्य पीतामे तथा पिण्डस्थाने तनुन्ते सिद्धान्नमः पृथिवीनामहीनां कमलनामधेयस्य पीतामे तथा पिण्डस्थाने पिण्डोपर्यन्ते जोडामृतं भोजनमस्तु शरणं सर्वलोकायां लज्जाया लक्ष्मणबलं शिवेशां वस्त्रावस्त्रस्यानि प्रियश्च मे पितृपितामह पिण्डोपर्यन्ते जोडामृतं प्रपितामह पिण्डस्थाने जोडामृतं भोजनमस्तु शरणं सर्वलोकाय लज्जाया लक्ष्मणबलं श्रीशां वस्त्रावस्त्रस्यानि प्रियस्मिन् गुं परिधास्यो यशोधार्ष्य दीर्घायत्वाय बलाय वर्धसे पितृपितामह पञ्चुनामधेयश्च पितामह प्रपितामह जयनामधेयश्च धविराम कमलनामधेयश्च एतत्ताः पिण्डस्थानि वस्त्राः साधने सूत्रवासुन्देन पूर्णमाः। ॐ श्रीहस्तने लक्ष्मीं च पत्न्यां होरात्रि कारुष्टे नक्षत्राणि सर्वलोको महिषाणां पितृपितामह पितृपितामह पञ्चुनामधेयश्च पितामहे तथा पिण्डस्थानि पुष्पं प्रपितामहीनां जयनामधेयश्च कमलनामधेयश्च कालसिंहिका विष्णुदेवा कामसि विष्णुदेवान् दैवा पूर्वकं एतत्ता पिण्डोपर्यन्ते पुष्पं क्षरान्नमगन्धद्वारां धुराधरसा नित्यपुष्टाङ्गली श्रीश्वरी सर्वभूतानां तां संप्रयस्तं पितृपितामह प्रपितामह पञ्चुनामधेयश्च प्रपितामहीनां प्रपितां धपितामहीनां एतत्ता पिण्डस्थाने गन्धं शिलान्नमगन्धद्वान्दर्शयते। कोण हलाय बुद्धि कोण पाठवते तुम दीपज्योति हरन्ते पापं दीपज्योति न पितृपितामह पञ्चुनामधेयश्च पितामह प्रपितामहीनां। प्रपितामह प्रपितामह जय राम यशोधविराम कमलनाम ऊट बड़बड़े कुलज्जल कर बहुसदंत दीर्घपरमाय कर जयवानस्य मंगल कर मंगलं भगवान विष्णु मंगलं मधुसूदन दुपटियालमा मंगलं मधुसूदन मंगलं पुंडरीकाक्ष्य दुपटा देखिले मंगलं पुंडरीकाक्ष्य मंगलं गणधापति झांग जयति झांग धूपं प्रपितामह कमलनाम ईशवा पिण्डस्थाने धूपं धान्यवाः धूपं धयति हस्ते कुशाख्यगन्धं गृहीत्वा दमं तिलामोटगाङ्गुबाखिरगन्धपुष्पाखिरं गृहीत्वा विष्णुवर विष्णुः विष्णुवर ध्यात्यादि एवं पूर्वोगताः गुणधृष्टायां पुण्यजं शोभन्येथोः नानाभेदनानाकानुशाखाशाकेकदेशाध्यायिने देव एतताः पिण्डस्थाने पितृपितामह पञ्चुनामह्यश्च पितामह प्रपितामह जयनामह्यश्च धपितामहीनान् कमलनामह्यश्च पिताम एतत्ता पिण्डदानाय नानादिव्यञ्जन नानादिपक्वफलं मोद्वं घृतादिलयापय च प्रपालक वस्त्रसहित शवा पिण्डवल्की लोपलङ्घाभागं ज्येष्ठं देशधार नमस्कार नमः ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। भूभागे वामजाने पाद्यं पिण्डपत्रं स्थापयेत्। पिण्डपत्र बघा पोहोचवा ना दुपडा पिंडान दिसोदे नाही। ओम कृणस्य बाजा रसतन्नो ओम भुवरभवा स्वाहा तत्सवितुर्वरेण्यं भर्गो देवहि धियोर्जनाः प्रचोदयात्। कृष्णाय गोविन्दं गोपीजन्नवलवाय साङ्गपाङ्गाय सपरिवाराय विष्णुवे नमः। तद्विष्णुं परं परं तदा पश्यन् सुरयाः दिविवं चक्षुरात् नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय चाः जगाधिताय कृष्णाय गोविन्दाय नमो नमः। ओं क्लीं कृष्णाय गोविन्दं गोपीजनवलवाय साङ्गपाङ्गाय सपरिवाराय विष्णुवे नमः। नमो नारायणाय विधिमहे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। पितृविनागसोत्राय तस्य पितामह पञ्चुनामधेयस्य पितामेतत्ता पिण्डपत्रस्थाने कुशाग्रे उदगन्नमः लेपभागं जलदस्ते शिरान्नवनागसोत्राय तस्य प्रपितामह प्रपितामह जयरामधेयस्य पितामेतत्ता पिण्डस्थाने कुशाग्रे उदगन्नमः लेपभागं जलदस्मै धविनामहीनां कमलनामधेयाः तस्य धविनामेतत्ता पिण्डस्थाने कुशाग्रे उदगन्नमः लेपभागं जलदस्मै शिरान्नमः कालकाम द्वैधवा पिण्डस्थाने कुशाग्रे उदगन्नमः लेपभागं जलदस्मै पिण्डो विजयन्ते जुहोन्गोमुनसन्नो देवीरभीष्टयाङ्गाप भुवन्तु विदे सञ्जारवे सवन्दनाः शरणं सर्वलोकाय लज्जाया लक्ष्मणबलं शुभेशा शुभेशं वस्त्रास्यामि प्रयस्तिरेङ्गुं परिधार्ष्यो ओम परिधार्ष्यो दशधार्ष्य दीर्घाय ताय बलाय वर्तसे पितृपितामह पञ्चुनामधेयश्च पितामह प्रपितामह जयनामधेयश्च धविनामहीनाङ्गुधा कमल कमलनामधेयश्च धविनामहि कालसिंहे गागा विश्वे देवा धूरसिंहे गा विश्वे देवानां दैवा पूर्वकं एतत्ता गृहे पिण्डो प्रियन्ते वस्त्रासाधनिशत्रवासुन्दे नमो नमः। ॐ गन्धर्वाणां धुराधर्धाः नित्यपुष्टाञ्जलिश्री इष्टवी सर्वभूतानां कामिं प्रयस्सं पिण्डस्थाने गन्धं शिरान्नवा पञ्चुनामधेयस्य पितामह प्रपितामह जयनामधेयस्य कमलनामधेयस्य पिण्डस्थाने गन्धं शिरान्नवाः यं शिवलिङ्गेन नमस्तुभ्यं सर्वपापविपनिस्नानो कुरुन्तत्यं शिवलोकं सुगतदिनागसुवत्ताय तस्य जयान् पितामह पञ्चुनामधेयश्च पितामह प्रपितामह जयनामधेयश्च पितामहीनां बुद्धापितामह कमलनामधेयश्च पितामहे पिण्डस्थाने पुष्पं शिलान्नमः पुष्पमुद्रां दर्शयति। ओम दीपज्योति परम ब्रह्मं दीपज्योति जनार्दनं दीपज्योति हरन्ते पापं दीपज्योति नमस्तुते पितृपितामह पञ्चुनामधेयश्च पितामह प्रपितामहीनां। तपितामह बुधपितामहीराङ्गेशवापिण्डस्थानि जयनामधेयश्चाङ्गबुधपिता कमलनामधेयश्चाङ्गपीता एतताः पिण्डस्थानि कालसिंहेका विश्वे देवा कामसिंहे दैवा पूर्वकं एतता गृहे पिण्डोपपिण्डस्थानि दीपं शिलान्नवाः पुनमनवरी कुलोज्ज्वलकर बहुशतन्त दीर्घपरमाय कर जयवानस्य मङ्गलकर एतता गृहे धनाधनमाकीर्त्यायु परमाय बुद्ध्यार्थकर महाप्रभु जयवानस्य वनस्पतिरसस्यागन्धाट्यां सुमनोहराः मरो मरो मधवातारदाय देवधुखरनिमादिन्न सिन्धवाः पितृपितामह प्रपितामह बुद्धपितामहीनां एतता पिण्डोष्टान् ଗୁଡ଼ଟେ ପକେଇ ଦଉନ ହେଇଯିବ। धूपं सिद्धान्नवाः नागसुवत्राय तस्य जयवानस्य पितामह पञ्चानामधेयस्य पितामे तथा पिण्डस्थानि धूपं सिद्धान्नवाः प्रपितामहानागा ନିଆସିନା ପକେଇଦେଲେ ତଳେ ପଡ଼ିଗଲା। ଚଟୁ ଉପରେ ପଡ଼ିଗଲା। पितामहानैषवा धूपं सिद्धान्न कमलनामधेयस्सङ्कालसिंह विष्णुदेवानां एषवा पिण्डस्थानि पिण्डोपर्यन्ते धूपं यथान्नवाः धूपमुद्यां दर्शयते। हस्ते कुशाक्षितं जलं गृहीत्वा, हस्ते कुशाक्षितं जलं गृहीत्वा जवाहतिरमूटकं गुबाक्षितगन्धपुष्पां विष्णुवर्धत्यादि एवं बलभोगताः गुणधिष्ठायां पुण्यजं शोभन्येथोः नानावेदनानाकानो शाखा शाकेको देशाध्यायिनी तस्या पितृ पितामह पितामह बुद्धा पितामह पञ्चानामधेयस्य पितामह पिण्डपत्रं पिण्डपत्याग्राण करे भूम्भागे वामदान पिण्डमध्यां दर्शयति आग्राणां स्पर्शयति। ॐ ब्रह्मणे नमः, श्री नमः, श्रीहुतासनाय नमः, भगवते वासुदेवाय। मङ्गलं भगवान् विष्णु मङ्गल मधुसूदन मङ्गलं पुण्डरीकाक्ष्या मङ्गलं गरुडध्वजां माधवो माधव विष्णु माधवो माधव हरिः सर्वे साधवे नित्यं सर्वकार्येषु माधवः। गङ्गा जमुना सरस्वती च गोदावरी नर्मदां कावेरी सरस्वतनयां चित्रतळा गण्डुके पुण्या पुण्यजले सहितं कुर्वन्तु ते मङ्गलं। ॐ नमो भगवते वासुदेवाय नमः। पिण्ड ଥୋଇଦିଅ ସେଠି। ଯୋଉ ବାଲି ଦେଇକି ଆସିବୁ। ନେଇଯାଉଛି ଛୁଆ। ଏଇ ଚନ୍ଦନ ଟିକେ ସମସ୍ତେ ଲଗ ଏପଟେ ଯା କରିବୁ। ସିଏ ଆସିଲେ ନବ ପିଣ୍ଡଟା, ଯା ଦେଇକି ଆସ। ସିଏ କ'ଣ କାମ କରୁଛି ଆଉ? ନେ ଲଗ। କୋଉଠି ପକେଇବି? ଏଇଠି ହେଇଗଲା। ଲଗା ଲଗା ଲଗା। ହ୍ୟାଲୋ। ଲଗେଇଦେବୁ। ହଁ, ଆସିଲେ। ଲଗା। ବୁଦ୍ଧିଆର ସାଦ ଛିଣ୍ଡେଇ ଯାଉଛି। ବୁଦ୍ଧିଆର ଏଇଠି ଅଛି, ସାଦ ଛିଣ୍ଡେଇ ଯାଉଛି, ଯୋଗାଡ଼ କର। ବୁଦ୍ଧିଆ ତାଙ୍କର ନାହିଁ ଏଙ୍କର ପଞ୍ଚ ବୁଦ୍ଧିଆ ସେ ବାପା ଜାଣିବେ ନା। ହଁ, ଭାଟପଡ଼ା ଜାଗା। ହଁ, ଏଇଠି ସାଦ ଛିଣ୍ଡେଇକି ପଳଉଛି ଶଳିବାଡ଼ି ହେଲା। ॐ यः सूर्यां श्रीशुभं तेजोराशि जगदपतेयन् गम्भावया भक्त्यान् ସବୁ ଜିନିଷ। सूर्यार्घ्यं नमस्तु देनादित्यं भास्करं दाः करोति दिने दिने जन्मान्तरं श्रीशुभं दारिद्र्यं लोपजायते विरञ्चि नारायणाय संग्रात्मने नमो नमः। गणे नारायणे रुद्रे अम्बिके भास्करं तथा भिन्ना भिन्न न कर्तव्यं पञ्चरेवं नमस्तुते, पञ्चरेवं नमस्तुते। ॐ गणनां तां गणपति गुं हवामहे, याणां तां प्रियपते गुं हवामहे, निधिरां तां निधिपते। गं भवामहे वशोर्वमां चण्डाकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगेर्विध्यान्यगम्यो वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथो विष्णुवे नमः। ॐ ध्याये नित्यं महेशं जगदीशं ହଁ ଥିଓ ଦେଖିବି। चारुचन्द्राङ्गुतांसौ रत्नगणपे दुराङ्गं परसो मृगवराही भीत्यष्टमं प्रसन्नो पद्मासीनं समदात्तमं ରାଜା ବାବୁ। उत्तमं वरगणे ब्रह्मां दिवसान्यं विश्वाद्यं विश्ववन्द्यं ଆସରେ। निखिलभयहरं ଜଡ଼ା। पञ्चवक्त्रं त्रिनेत्रं ॐ श्री शुभं भवतो शुभं भवतो शुभं भवतो विपनघनदन्तसहस्रभानव समीतार्थप्रणकामधेरवाः अपार पार संसार समुद्र सेरवाः पन्नान्बुदे ब्राह्मणं बालेरवः सर्वेरवग्राः एकादशस्तां फलदा भवन्तु कन्धलक्ष्मी तीरानष्टो मार्कण्डे जीविकानष्टुरेरवानस्य एतत्ता गृहे धनाधर्मविद्यायु परमाय बुद्ध्यार्थौ धन धन गोपलक्ष्मी चतुर्वर्गं फलप्राप्त्यार्थं सर्वारिष्टं यान्ति पापं पापकर्माः पापात्तां पापसम्भवाः त्रैवां त्वमिरूपाख्यं सर्वपापं सर्वक्लेशं सर्वदुःखं सर्वोदारिद्र्यं हरोहराः सर्वाशत्रुहरोहराः विपनघनदन्तसहस्रभानव समीतार्थप्रणकामधेनवः अपार संसार समुद्रशैरवाः पन्नान्बुडे ब्राह्मणं पारेणवश्रीहस्तते लक्ष्मीन्द्रपत्न्यां अहोरात्रे पारुषे नक्षत्राणि मनविधान धनवती पुत्रवती सौभाग्यवती भव अयस्त्वलक्ष्मीवयवानस्य सर्वारिष्टसन्धिकरः ଚନ୍ଦନ ହଁ ଲଗେଇ ଦେ। सर्वारोग्यकरः पितृलोक मातृलोक मातृलोक सर्वारिष्ट ନାଇଁ, ସେ ଆଇବ। ଆରେ। ଜ୍ଞାନ ଏଥର ଦେଇଦିଅ। ସେ ଆସୁନି। ଦେଇଦେ ମା, ପଇସା ଦେଇଦେ। ଆଉ ସେଟା ଗୋଟେ ରଖିଦେଇଥା, ମୁଁ ଆସୁଛି ତାଙ୍କର ଶ୍ରାଦ୍ଧ ଛିଣ୍ଡେଇକି ହେଲା। ଏଇଟା ଗୋଟେ ସେଇଠି ଜରି ବାନ୍ଧୁ, ସେଇଟା ଗୋଟେ ଜରି ବାନ୍ଧୁ। ଦେବୀ ବ୍ରାହ୍ମଣ ବ୍ରାହ୍ମଣାୟ ଗାମୁଛା ଅଛି କି?